श्रीरामसहस्रनामस्तोत्रम्। अस्य श्रीरामसहस्रनामस्तोत्रमहामन्त्रस्य भगवान् ईश्वर ऋषिः अनुष्टुप् छन्दः। श्रीरामः परमात्मा देवता। श्रीमान् महाविष्णुरिति बीजं गुणभृन् निर्गुणो महानिति शक्तिः संसारतारको राम इति मन्त्रः। सच्चिदानन्दविग्रह इति कीलकम् अक्षयः पुरुषः साक्षीति कवचम् अजेयः सर्वभूतानाम् इत्यस्त्रं राजीवलोचनः। श्रीमानिति ध्यानं श्रीरामप्रीत्यर्थे दिव्यसहस्रनामजपे विनियोगः। ध्यानं श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुम् अरविन्ददलायदाक्षं रामं निशाचरविनाशकरं नमामि। नीलाम्बुजश्यामलकोमलाङ्गं सीतासमारोपितवामभागं पाणौ महासायकचारुचापं नमामि रामं रघुवंशनाथं। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। ध्यायेत् आजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासोवसानं नवकलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढ सीतामुखकमलमिललोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुरुजटामण्डलं रामचन्द्रं नीलाम्भोदरकान्तिकान्तमनुषं वीरासनाध्यासिनं मुद्रां ज्ञानमयीं दधानमपरं हस्ताम्बुजं जानुनी सीतां पार्श्वगतां सरोरुहकरां विद्युन्निभां राघवं पश्यन्तीं मुकुटाङ्गादादिविविधकल्पोज्ज्वलाङ्गं भजे। स्तोत्रं राजीवलोचनः श्रीमान् श्रीरामो रघुपुङ्गवः रामभद्रः सदाचारो राजेन्द्रो जानकीपतिः अग्रगण्यो वरेण्यच्च वरदः परमेश्वरः जनार्दनो जितमित्रः परार्धैकप्रयोजनः विश्वामित्रप्रियोदान्तः शत्रुजिशत्रुतापनः सर्वज्ञः सर्वदेवादिः शरण्यो वालिमर्दनः ज्ञानभाव्यो परिच्छेद्यो वाग्मी सत्यव्रतः शुचिः ज्ञानगम्यो दृढप्रज्ञः करध्वंसी प्रतापवान् द्युतिमानात्मवान् वीरो जितक्रोधोरिमर्दनः विश्वरूपो विशालाक्षः प्रभुः परिव्रूढो दृढः ईशः खड्गधरः श्रीमान् कौसलेयो नसूयकः विपुलांशो महोरस्कः परमेष्टि परायणः सत्यव्रतः सत्यसन्धो गुरुः परमधार्मिकः लोकज्ञो लोकवन्द्यश्च लोकात्मा लोककृत्परः अनादिर्भगवान् सेव्यो जितमायो रघूद्वः रामो दयाकरो दक्षः सर्वज्ञः सर्वपावनः ब्रह्मण्यो नीतिमान् गोप्ता सर्वदेवमयो हरिः सुन्दरः पीतवासश्च सूत्रकारः पुरातनः सौम्यो महर्षिः कोदण्डी
सर्वज्ञः सर्वकोविदः कविः सुग्रीववरदः सर्वपुण्याधिकप्रदः भव्यो जितारिषड्वर्गो महोदारो घनासनः सुकीर्तिरादिपुरुषः कान्तः पुण्यकृतागमः अकल्मषः चतुर्बाहुः सर्ववासो दुरासदः स्मितभाषी निवृत्तात्मा स्मृतिवान् वीर्यवान् प्रभुः धीरो दान्तो घनश्यामः सर्वायुध विशारदः आध्यात्मयोगनिलयः सुमना लक्ष्मणाग्रजः सर्वतीर्थमयः सूरः सर्वयज्ञफलप्रदः यज्ञस्वरूपी यज्ञेशो जरामरणवर्जितः वर्णाश्रमकरो वर्णे शत्रुजित्पुरुषोत्तमः विभीषणप्रतिष्ठाता परमात्मा परात्परः प्रमाणभूतो दुर्ज्ञेयः पूर्णः परपुरञ्जयः अनन्तदृष्टिरानन्दो धनुर्वेदो धनुर्धरः गुणाकरो गुणश्रेष्ठः सच्चिदानन्दविग्रहः अभिवन्द्यो महाकायो विश्वकर्मा विशारदः विनीतात्मा वीतरागः तपस्विषु जनेश्वरः कल्याणप्रकृतिः कल्पः सर्वेशः सर्वकामदः अक्षयः पुरुषः साक्षी केशवः पुरुषोत्तमः लोकाध्यक्षो महामायो विभीषणवरप्रदः आनन्दविग्रहो ज्योतिर्हनुमत्प्रभुरव्ययः भ्राजिष्णुः सहनो भोक्ता सत्यवादी बहुश्रुतः सुखदः कारणं कर्ता भवबन्ध विमोचनः देवचूडामणिर्नेता ब्रह्मण्यो ब्रह्मवर्धनः संसारोत्तारको रामः सर्वदुःखविमोक्षकृत् विद्वत्त्वमो विश्वकर्ता विश्वहर्ता च विश्वधृत् नित्यो नियतकल्याणः सीताशोकविनाशकृत् काकुत्स्थः पुण्डरीकाक्षो विश्वामित्रभयापः मारीचमदनो रामो विराधवधपण्डितः दुःस्वप्ननाशनो रम्यः किरीटी त्रिदशाधिपः महाधनुर्महाकायो भीमो भीमपरक्रमः तत्त्वस्वरूपी तत्त्वज्ञः तत्त्ववादी सुविक्रमः भूतात्मा भूतकृत्स्वामी कालज्ञानी महापटुः अनिर्विण्णो गुणग्राही निष्कलङ्कः कलङ्कः स्वभावभद्रः शत्रुघ्नः केशवः स्थाणुरीश्वरः भूतादिः शम्भुरादित्यः स्थविष्णुः शाश्वतो ध्रुवः कवची कुण्डली चक्री खड्गी भक्तजनप्रियः अमूर्च्छुर्जन्मरहितः सर्वजित् सर्वगोचरः अनुत्तमो अप्रमेयात्मा सर्वादिर्गुणसागरः समः समात्मा समगो जटामुकुटमण्डितः अजेयः सर्वभूतात्मा विक्ष्वक्षेणो महातपः लोकाध्यक्षो महाबाहुरमृतो वेदवित्तमः सहिष्णुः सद्गतिः शास्ता विश्वयोनिर्महाद्युतिः अतीन्द्रवूर्जितः प्रांशुरुपेन्द्रो वामनो बली
धनुर्वेदो विधाता च ब्रह्मविष्णुश्च शङ्करः हंसो मारीचिर्गोविन्दो रत्नगर्भो महामतिः व्यासो वाचस्पति सर्वदर्पितासुरमर्दनः जानकीवल्लभः पूज्यः प्रकटः प्रीतिवर्धनः सम्भवोतीन्द्रियो वेद्यो निर्देशो जाम्बवत्प्रभुः मदनो मदनो व्यापी विश्वरूपो निरञ्जनः नारायणोऽग्रणिः साधुर्जटायुप्रीतिवर्धनः नैकरूपो जगन्नाथः सुरकार्यहितः स्वभुः जितक्रोधो जितारातिः प्लवगाधिपराज्यदः वसुदः सुभजो नैकमायो भव्यप्रमोदनः चण्डांशुः सिद्धिदः कल्पः शरणागतवत्सलः अगदो रोगहर्ता च मन्त्रज्ञो मन्त्रभावनः सौमित्रिवत्सलो दुर्यो व्यक्ताव्यक्तस्वरूपदृक् वसिष्ठो ग्रामिणीः श्रीमाननुकूलः प्रियंवदः अतुलः सात्विको धीरः शरासनविशारदः ज्येष्ठः सर्वगुणोपेतः शक्तिमांस्तटाकान्तकः वैकुण्ठः प्राणिनां प्राणः कमटः कमलापतिः गोवर्धनधरो मत्स्यरूपः कारुण्यसागरः कुम्भकर्णप्रभेत्ता च गोपीगोपालसंवृतः मायावी स्वापनो व्यापी रैणुकेयबलापः पिनाकमदनो वञ्जः समर्थो गरुडध्वजः लोकत्रयाश्रयो लोकभरितो भरताग्रजः श्रीधरः सद्गतिर्लोकसाक्षी नारायणो बुधः मनोवेगी मनोरूपी पूर्णः पुरुषपुङ्गवः यदुश्रेष्ठो यदिर्पतिर्भूतवासः सुविक्रमः तेजोधरो धराधराच्च चतुर्मूर्तिर्महानिधिः चाणूरमर्दनो दिव्यः शान्तो भरतवन्दितः शब्दातिगो गभीरात्मा कोमलाङ्गः प्रजागरः लोकगर्भः शेषशायी क्षीराब्धिनिलयो मलः आत्मयोनिरदीनात्मा सहस्राक्षः सहस्रपात् अमृतांशुर्महागर्भो निवृत्तविषयसृहः त्रिकालग्नो मुनिः साक्षी विहाय सगतिः कृती पर्जन्यः कुमुदो भूतवासः कमललोचनः श्रीवत्सवक्षाः श्रीवासो वीरः लक्ष्मणाग्रजः लोकाभिरामो लोकारिमर्दनः सेवकप्रियः सनातनतमो मेघश्यामलो राक्षसान्तकृत् दिव्यायुधधरः श्रीमान् अप्रमेयो जितेन्द्रियः भूदेवमद्यो जनकप्रियकृत् प्रपितामहः उत्तमः सात्विकः सच्चः सच्चसन्धस्त्रीविक्रमः सुव्रतः सुलभः सूक्ष्मः सुघोषः सुखदः सुधीः दामोदरोच्युतः सारङ्गी वामनो मधुराधिपः देवकीनन्दनः सौरिः सूरः कैटभमर्दनः सप्ततालप्रभेता च मित्रवंशप्रवर्धनः कालस्वरूपी कालात्मा कालः कल्याणदः कविः संवत्सरऋतुः पक्षो ह्यानं दिवसो युगः स्तव्यो विविक्तो निर्लेपः सर्वव्यापी निराकुलः
अनादिनिधनः सर्वलोकपूज्यो निरामयः रसो रसज्ञः सारज्ञो लोकसारो रसात्मकः सर्वदुःखातिगो विद्याराशिः परमगोचरः शेषो विशेषो विगतकल्मषो रघुनायकः वर्णश्रेष्ठो वर्णव्याहो वर्ण्यो वर्ण्यगुणोज्ज्वलः कर्मसाक्ष अमरश्रेष्ठो देवदेवः सुखप्रदः देवादिदेवो देवर्षि देवासुर नमस्कृतः सर्वदेवमया चक्री सारङ्गपाणिरनुत्तमः मनोबुद्धिरहङ्कारः प्रकृतिः पुरुषो अव्ययः अहल्यापावनः स्वामी पितृभक्तो वरप्रदः न्यायोन्यायी नयी श्रीमन्नयो नगधरो ध्रुवः लक्ष्मी विश्वाम्भरभर्ता देवेन्द्रो बलिमर्दनः वाणीरिमर्दनो यज्वानुत्तमो मुनिसेवितः देवाग्रणी शिवध्यानतत्परः परमः परः सामगानप्रियो क्रूरः पुण्यकीर्तिः सुलोचनः पुण्यः पुण्याधिकः पूर्वः पूर्णः पुरायिता रविः जटिलः कल्मषध्वान्त प्रभञ्जन विभावसुः अव्यक्तलक्षणो व्यक्तो दशस्य द्वीपकेसरी कलानिधिः कलारूपो कमलानन्दवर्धनः जियोजितारिः सर्वादिः शमनो भवभञ्जनः अलङ्करिष्णुरचलो रोचिष्णुर्विक्रमोत्तमः असुः शब्दपतिः शब्दगोचरो रञ्जनो रघुः निःशब्दः प्रणवो माली स्थूलः सूक्ष्मो विलक्षणः आत्मयोनिरयोनिच्च सप्तजिह्व सहस्रपात् सनातनतमः स्रग्वी पेसलो जविनाम्बरः शक्तिमान् शङ्खवृन्नादः कदा पद्मरथाङ्गभृत् निरीहो निर्विकल्पच्च चिद्रूपो वीतसाध्वासः शताननः सहस्राक्षः शतमूर्तिर्घनप्रभः हृत्पुण्डरीकशयनः कठिनोद्रव एव च उग्रो ग्रहपतिः कृष्णो समर्थो नर्थनाशनः अधर्मशत्रुः रक्षोघ्नोः पुरुहूतः पुरुष्ठतः ब्रह्मगर्भो बृहद्गर्भो धर्मधेनुर्धनागमः हिरण्यगर्भो ज्योतिष्मान् सुललाटः सुविक्रमः शिवपूजारतः श्रीमान् भवानी प्रियकृद्वसी नरो नारायणः श्यामः कपर्दी नीललोहितः रुद्रः पशुपतिः स्थाणुर्विश्वामित्रो द्विजेश्वरः मातामहो मातरीश्वाविरञ्चो विष्टरश्रवाः अक्षोभ्यः सर्वभूतानां चण्डः सच्च पराक्रमः वालाखिल्यो महाकल्पः कल्पवृक्षः कलाधरः निधागस्थापनो मोघः परबलापहृत् कबन्धमथनो दिव्यः कम्बुग्रीवः शिवप्रियः शङ्खोनिलः सुनिष्पन्नः सुलभः शिशिरात्मकः असंसृष्टोतिदिः शूरः प्रमदादिपापनाशकृत् वसुश्रवः कव्यवाहः प्रतप्तो विश्वभोजनः रामो नीलोत्पलश्यामो ज्ञानस्कन्धो
महाद्युतिः पवित्रपादः पापारिर्मणिपूरो नभो गतिः उत्तरणो दुष्कृतिः दुर्दर्शो दुस्सहो भयः अमृते सोऽमृतवपुः धर्मी धर्मः कृपाकरः भर्गो विवस्वानादित्यो योगाचार्यो दिवस्पतिः उदारकीर्तिरुद्योगी वाक्मयः सदसन्मयः नक्षत्रमालीनाकेशः स्वाधिष्ठानषडाश्रयः चतुर्वर्गफलो वह्नि शक्तित्रयफलं निधिः निधानगर्भो निर्व्याजो गिरीशो व्यालमर्दनः श्रीवल्लभः शिवारम्भः शान्तिर्भद्रः समञ्जसः भूषयो भूतिकृद्भूतिर्भूषणो भूतवाहनः अकायो भक्तकायस्थः कालज्ञानी महावटुः परार्थवृत्तिरचलो विविक्तः श्रुतिसागरः स्वभावभद्रो मध्यस्थः संसारभयनाशनः वेद्यो वैद्यो वियद्गोप्ता सर्वामरमुनीश्वरः सुरेन्द्रः करणं कर्म कर्म कृत्कर्म अधोक्षजः ध्येयो धुर्यो धराधीशः सङ्कल्पः सर्वारिपतिः परमार्धगुरुर्वृद्धः शुचिराश्रितवत्सलः विष्णुर्जिष्णुर्विभुर्यज्ञो यज्ञेशो यज्ञपालकः प्रभुविष्णुर्ग्रसिष्णुश्च लोकात्मा लोकभावनः केशवः केशिः काव्यः कविः कारणकारणम् कालकर्ता कालशेषो वासुदेवः पुरुषष्ठतः आदिकर्ता वराहच्च माधवो मधुसूदनः नारायणो नरो हंसो विक्षक्षेणो जनार्दनः विश्वकर्ता महायज्ञो ज्योतिष्मान् पुरुषोत्तमः वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः नारसिंहो महाभीमो वक्रदंष्ट्रो नखायुधः आदिदेवो जगत्कर्ता योगीशो गरुडध्वजः गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः पद्मनाभो ऋषिकेशो धाता दामोदरः प्रभुः त्रिविक्रमश्रीलोकेशो ब्रह्मेशः प्रीतिवर्धनः वामनो दुष्टदमनो गोविन्दो गोपवल्लभः भक्तप्रियोच्युतः सच्चः सच्चकीर्तिर्धृतिः स्मृतिः कारुण्यं करुणो व्यासः पापः शान्तिवर्धनः संन्यासी शास्त्रतत्त्वज्ञो मन्दराद्रिनिकेतनः बदरीनिलयः शान्ततपस्वी वैद्युतप्रभः भूतवासो गुहवासः श्रीनिवासः श्रियः पतिः तपोवासो मुदावासः सच्चवासः सनातनः पुरुषः पुष्करः पुण्यः पुष्कराक्षो महेश्वरः पूर्णमूर्तिः पुराणज्ञः पुण्यदः पुण्यवर्धनः शङ्खी चक्री गदे सारङ्गी लाङ्गली मुसली हली किरीटी कुण्डली हारी मेखली कवची ध्वजी योद्धा जेता महावीर्यः शत्रुजिच्छत्रुतापनः शास्त्रकरः शास्त्रं शङ्कर शङ्करस्तुतः
सारथिः सात्विकः स्वामी सामवेदप्रियः समः पवनः साहसः शक्तिः सम्पूर्णाङ्गः समृद्धिमान् सर्वदः कामदः श्रीदः कीर्तिदो कीर्तिनाशनः मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकेतनः सर्वात्मा सर्वलोकेशः प्रेरकः पापनाशनः सर्वदेवो जगन्नाथः सर्वलोकमहेश्वरः सर्गस्थित्यान्तकृद्देवः सर्वलोकसुखावः अक्षयः शाश्वतोऽनन्तः क्षयवृद्धि विवर्जितः निर्लेपो निर्गुणः सूक्ष्मो निर्विकारो निरञ्जनः सर्वोपाधिविनिर्मुक्तः सत्तामात्र व्यवस्थितः अधिकारी विभुर्नित्यः परमात्मा सनातनः अचलो निर्मलो व्यापी नित्यतृप्तो निराश्रयः श्यामो युवा लोहिताक्षो दीप्तास्यो मितभाषणः आजानुबाहु सुमुखः शिवस्कन्धो महाभुजः सत्यवान् गुणसम्पन्नः स्वयं तेजः सुदीप्तिमान् कालात्मा भगवान् कालः कालचक्रप्रवर्तकः नारायणः परञ्ज्योतिः परमात्मा सनातनः विश्वगोप्ता च विश्वभोक्ता च शाश्वतः विश्वेश्वरो विश्वमूर्ति विश्वात्मा विश्वभावनः सर्वभूतसुहृच्छान्तः सर्वभूतानुकम्पनः सर्वेश्वरेश्वरः सर्वः श्रीमान् आश्रितवत्सलः सर्वगः सर्वभूतेशः सर्वभूताशयस्थितः अभ्यन्तरस्थः तमसश्चेत नारायणः परः अनादिनिधनः स्रष्टा प्रजापति पतिर्हरिः नरसिंहो ऋषिकेशः सर्वात्मा सर्वदृग्वसी जगतततुष चैव प्रभुर्नेता सनातनः कर्ता धाता विधाता च सर्वेषां प्रभुरीश्वरः सहस्रमूर्धा विश्वात्मा विष्णुर्विश्वदृग्व्ययः पुराणपुरुषः स्रष्टा सहस्राक्षः सहस्रपात् तत्त्वं नारायणो विष्णुर्वासुदेवः सनातनः परमात्मा परं ब्रह्म सच्चिदानन्द विग्रह परञ्ज्योतिः परन्धामः पराकाशः परात्परः अच्युतः पुरुषः कृष्णः शाश्वतः शिव ईश्वरः नित्यः सर्वगतः साणुरुग्रः साक्षी प्रजापतिः हिरण्यगर्भः सविता लोककृल्लोकभृद्विभुः रामः श्रीमान् महाविष्णुर्जिष्णुर्देवहितावः तत्त्वात्मा तारकं ब्रह्म शाश्वतः सर्वसिद्धिदः अकारवाच्यो भगवान् श्रीर्भूनीलापतिः पुमान् सर्वलोकेश्वरः श्रीमान् सर्वज्ञः सर्वतोमुखः स्वामी सुशीलः सुलभः सर्वज्ञः सर्वशक्तिमान् नित्यः सम्पूर्णकामच्च नैसर्गिकसुहृत्सुखी कृपापि उषा जलधिः शरण्यः सर्वदेहिनां श्रीमन्नारायणः स्वामी जगतां पतिरीश्वरः श्रीशः शरण्यो भूतानां संश्रिताभीष्टदायकः अनन्तः श्रीपतिरामो गुणभृन् निर्गुणो महान्
इति आनन्दरामायणे वाल्मीकिये श्रीरामसहस्रनाम स्तोत्रम्।